ईपीजी पाठशालायाम् अत्र भवतां समेषां स्वागतं शुभाभिनन्दनं च। मम नाम डॉक्टर विष्णुपद महापात्र, श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य नव्यन्याय विभागे सहाचार्य पदेन कार्यरतोऽस्मि। मत्कृते निर्धारित विषयः विद्यते न्याय सिद्धांत मुक्तावल्या अनुमानखंडः। तत्र अनुमानखंडे ये विषयाः आचार्यैः परिगणिता तेषु विषयेषु हेत्वाभास विषयम् अधिकृत्य अद्य अत्र भवतां समक्षं किञ्चित् उपस्थापयामः, अध्यापयामश्च। तत्र अनुमानं तु व्याप्तिज्ञानात्मकं वा भवतु, लिंग परामर्शात्मकं वा भवतु, तद्विषयिणी चर्चा पूर्व उपक्रमे अस्माभिः कृता। वस्तुतः अनुमितौ करणमेव अनुमानं भवति। अनुमितिश्च व्याप्ति विशिष्ट पक्षधर्मता ज्ञानजन्यं ज्ञानं भवति। अनुमितौ व्यापारः परामर्शः भवति, करणं च व्याप्ति ज्ञानं भवति इति न्याय सिद्धांत मुक्तावलिकारैः विश्वनाथ पंचानन भट्टाचार्यैः अनुमानखंडस्य प्रारंभे उपस्थापितं व्यापारस्तु परामर्शः करणं व्याप्तिधीर भवेत् अनुमायाम्। ज्ञायमानं लिंगं तु करणं नहि अनागतादिलिंगेन न स्याद् अनुमितिस्तदा। अर्थात अनुमितौ व्यापारो भवति परामर्शः, स च परामर्शः कीदृश इति जिज्ञासायां तैरपि कारिकामुखेन उक्तं व्याप्यस्य पक्षवृत्तित्वधि परामर्श उच्यते। एवंच परामर्श लक्षण घटकीभूता या व्याप्ति सा व्याप्ति का इति जिज्ञासायामपि पूर्वपक्ष रूपेण साध्यवदन्य निरूपित वृत्तित्वाभावः इति व्याप्ते लक्षणं। पुनः इदं वाच्यं ज्ञेयत्वादिति केवलान्नै साध्यक सद्धेतौ अव्याप्ते परिहारार्थं सिद्धांत लक्षणस्य उद्भावनं कृतम्। अथवा हेतुमन्निष्ठा विरहा प्रतियोगिना साध्येन हेतुरेकाधिकरण्यं व्याप्तिरुच्यते। तथा परम अपरा घटकीभूता या पक्षधर्मता विद्यते तस्याः पक्षधर्मताया किं स्वरूपम् इति जिज्ञासायां कारिकामुखेन तैः आचार्यैः इत्थं प्रतिपादितं सिसाधैषया शून्या सिद्धिर्यत्र न विद्यते सपक्षस्तत्र वृत्तित्वज्ञानाद् अनुमितिर्भवेत्। अर्थात सिसादैसा विरह विशिष्ट सिद्ध भाव पक्षता भवति। एतेन किं जायते व्याप्ति ज्ञानस्य पक्षधर्मता ज्ञानस्य च जनकतावच्छेदकतया अनुमितौ कारणत्वं विद्यते। सा च व्याप्ति कुत्र अस्ति इति जिज्ञासायाम् उच्यते। साध्यस्य व्याप्ति यदि हेतु विद्यते अपरं च हेतु पक्षधर्मता भी विद्यते तादृश हेतु सद्धेतु भवति। अर्थात व्याप्ति विशिष्ट पक्षधर्मतावत्वं सद्धेतुत्वम्। अर्थात यस्मिन् हेतौ व्याप्तिरपि विद्यते पक्षधर्मता च विद्यते अनयोः विद्यमानत्वात् अयं हेतुः सद्धेतु पदवाच्यो भवति। यथा पर्वतो वन्यमान् धूमादित्यत्र धूम हेतु भवति। अत्र धूमे वह्नेः व्याप्तिरपि विद्यते, धूमे च पर्वतवृत्तितापि विद्यते इति कृत्वा धूमस्य सद्धेतुत्वं। स एव धूमः नाम सद्धेतु विशिष्टः धूमः स्वसाध्यं वह्निरूपं साध्यं साधयितुं समर्थो भवति। यदि सद्धेतु एव स्वसाध्यं साधयितुं समर्थो भवति चेत् तर्हि तद् विपरीत हेतु अस्ति न वा इति शिष्य मनसि जिज्ञासा भवति। तस्याः जिज्ञासायाः अपाकरणाय अत्र न्यायशास्त्रे हेत्वाभासस्य प्रकल्पना विद्यते। एवंच पंचरूप विशिष्ट हेतुः अन्वय व्यतिरेकी हेतु भवति। पंचरूपाणि पक्षसत्व, सपक्षसत्व, विपक्षासत्व,
अबाधितत्व असत् प्रतिपक्षितत्वानि इति पंचरूपाणि यस्मिन् हेतौ विद्यते सोपि स्वसाध्यं साधयितुं समर्थो भवति। परंतु केवलान्नै हेतौ नाम इदं वाच्यं ज्ञेयत्वात् इत्यत्र ज्ञेयत्व हेतौ किं भवति, तत्र विपक्षासत्वं नास्ति। यतो हि वाच्यत्व ज्ञेयत्वयोः सर्वत्र विद्यमानत्वात् तत्र विपक्षासत्वं ग्रहीतुं नैव शक्यते। तथापि तत्र चतुरूपपन्न हेतुः ज्ञेयत्व हेतुः वाच्यत्व रूपं साध्यं साधयितुं समर्थो भवति। केवल व्यतिरेकी हेतु भवति जीवत् शरीरं सात्मकं प्राणादिमत्वात् इत्यत्र प्राणादिमत्व हेतु सपक्षसत्वस्य अविद्यमानत्वात्। कुत इति चेत् निश्चित साध्यवान् सपक्ष भवति, सात्मकत्वं यत् साध्यं भवति तस्य निश्चय जीवशरीरं व्यतिरिच्य कुत्रापि न भवति इति कृत्वा सपक्ष सत्वस्य अविद्यमानत्वात् तथापि सपक्ष सत्वं परित्यज्य चतुरूपपन्न अयं हेतु भवति, प्राणदिमत्व हेतु भवति, सोपि सात्मकत्व रूपं साध्यं साधयितुं समर्थो भवति। परंतु द्वाभ्यां यदि एतादृशा कोऽपि हेतु भवति, पक्षसत्व सपक्षसत्वादि द्वाभ्यां अर्थात रूपद्वय विशिष्टो वा भवतु रूपत्रयो वा विशिष्टो भवतु, एतादृश हेतुः स्वसाध्यं साधयितुं समर्थ न भवति इति कृत्वा हेत्वाभासस्यापि परिकल्पना अत्र दृश्यते। स च हेत्वाभासः कीदृशः सामान्य रूपेण इत्थं वक्तुं शक्यते। असद्धेतु एव हेत्वाभास पदवाच्य भवति। तर्हि तत्र सद्धेतु यदि स्वसाध्यं साधयितुं समर्थो भवति तर्हि कोऽसौ असद्धेतुः इति जिज्ञासा भवति। यत्र हेतौ व्याप्ति विद्यते पक्षधर्मता भी विद्यते, अपरंच पंचरूपाणि अपि विद्यन्ते, तादृश हेतुः स्वसाध्यं साधयितुं समर्थो भवति चेत् तद्विपरीतः कः हेतुः इति जिज्ञासायां हेत्वाभासस्य निरूपणं विद्यते। तत्र इदमपि ज्ञातव्यं यथा तत्त्वज्ञानं मोक्षस्य साधकं भवति तथैव मिथ्याज्ञानम् अपि तत्र अपेक्षितं भवति। अयं घटः यदि पटादौ मिथ्याज्ञानं भवति तादृशं मिथ्याज्ञानं तु तत्त्वज्ञानेनैव परिहर्तुं शक्यते। अर्थात यथा तत्त्वज्ञानस्य उपयोगित्वं भवति तथैव अयथार्थ ज्ञानस्यापि उपयोगित्वं मोक्षे भवति। यदि मिथ्याज्ञानमेव न स्यात् तर्हि तत्त्वज्ञानस्य उपयोगिता नास्ति। तथैव सद्धेतु यदि स्वसाध्यं साधयितुं समर्थो भवति तर्हि असद्धेतुरपि तत्त्वज्ञाने प्रयोजकं भवति। अतएव तत्त्वचिन्तामणिकारैः गंगेशोपाध्यायैः इत्थं प्रतिज्ञातम्। अथ हेत्वाभासः तत्त्वनिर्णय विजय प्रयोजकत्वात् निरूप्यन्ते। एतेन ज्ञायते यथा सद्धेतोः तत्त्वनिर्णये उपयोगित्वं विद्यते तथैव असद्धेतो ज्ञानमपि तत्त्वनिर्णये विजये च कारणं वा प्रयोजकं भवति इति। स च हेत्वाभासः कस्मिन् अर्थे प्रयुक्तः, तस्य हेत्वाभासस्य किं सामान्य लक्षणं, तस्या का व्युत्पत्ति, तस्य कति भेदाः सन्ति इत्यादिकं विषयं मनसि निधाय अत्र किञ्चित् उपस्थाप्यते। तत्र मुक्तावलिकारैः आदौ हेत्वाभासस्य विभागः कृतः। अनैकान्तो विरुद्धश्चाप्यसिद्ध प्रतिपक्षितः कालात्तया पदिष्टश्च हेत्वाभासास्तु पंचधा।
यथा सूत्रकारी प्रमाण प्रमेयादि षोडश पदार्थ निर्वचने हेत्वाभासस्य पृथक पदार्थ रूपेण पदार्थांतरत्वं प्रकल्पितम्। यथा हि प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णयवाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानां तत्वज्ञाना निश्रेयसाधिगमः इति प्रथम सूत्रे तैः सूत्रकारैः षोडश पदार्थानां उल्लेखः कृतः। तेषु षोडश पदार्थेषु त्रयोदश पदार्थः भवति हेत्वाभासः। तैरपि सूत्रकारैः आदौ अनेकांत विरुद्ध प्रकरण सम साध्य सम कालातीतः पंच हेत्वाभासा इति तैः प्रतिज्ञातम्। तेषां सूत्रं भवति अनेकांत विरुद्ध प्रकरण सम साध्य सम कालातीतः हेत्वाभासः। एतेन ज्ञायते आदौ सूत्रकारैरपि हेत्वाभासस्य विभागः कृतः, तथैव मुक्तावलिकारैरपि अत्र विभागः एव प्रतिपादितः। अनेकांत विरुद्धश्च अप्यसिद्ध प्रतिपक्षितः कालात्ययापदिष्टश्च हेत्वाभासस्तु पंचधा इति कारिकायां। परन्तु अत्र सिद्धांत विद्यते। आदौ सामान्य लक्षणं वक्तव्यं, तदनन्तरं च तस्य विभागः कर्तव्यः। परन्तु अत्र मुक्तावली ग्रंथे आदौ कारिकायां विश्वनाथ पंचानन भट्टाचार्यैः आदौ विभागः प्रदर्शितः। मुक्तावल्यां तु तैः आदौ लक्षणस्य निर्देशः कृतः। तत्रापि यद् बोधनीयं विद्यते तत्तु आदौ उपस्थाप्यते। तत्र इदं ज्ञेयं सूत्रकारैः यो हि साध्यसमः पदार्थः उल्लिखितः तस्य अर्थः भवति असिद्धः। एवंच प्रकरणसम इति यो हि शब्दः तैः प्रयोगः कृतः तस्य अर्थः भवति सत्प्रतिपक्षितः। कालात्ययापदिष्ट इति शब्दः जो हि आचार्यैः सूत्रकारी प्रतिपादितः तस्य अर्थः भवति बाधितः। एतेन ज्ञायते सव्यविचारः, विरुद्ध, असिद्ध, सत्प्रतिपक्षितः, बाधितश्च पंच हेत्वाभासः विद्यन्ते खलु न्यायशास्त्रे। तत्र हेत्वाभास शब्दस्य का व्युत्पत्ति तच् ज्ञानात् पूर्वम् आदौ हेत्वाभास निरूपणे का संगति इत्यपि ज्ञेया। संगतिम अंतरा पदार्थस्य वा पदार्थांतरस्य निरूपणं न भवति तर्हि सद्धेतु निरूपणानन्तरम् असद्धेतु निरूपणे का संगति इति जिज्ञासायां तत्र एतदेव वक्तुं शक्यते। तत्र प्रसंगस्यैव संगतित्वं भवति। यतो हि अनन्तराभिधान प्रयोजक जिज्ञासाजनक स्मरणानुकूल संबंधत्व रूपं वा भवतु यन्निरूपणाभ्यवहितोत्तर यन्न निरूपणीयो भवति स तन्निरूपित संगतिमान् भवति एतादृशं वा सामान्य लक्षणं भवतु। परन्तु सा च संगति न्यायशास्त्रे षड्विधा विद्यन्ते। तासु संगतिषु प्रथमा संगति भवति प्रसंग संगति। स्मृतस्य उपेक्षा अनहरत्वं प्रसंगत्वम् अर्थात स्मृति विषयतावच्छेदकत्वे सति द्वेष विषयता अनवच्छेदकत्वमेव प्रसंगत्वं भवति। अतः सद्धेतु निरूपणानन्तरं शिष्याणां जिज्ञासा भवति के असद्धेतवः इति जिज्ञासाया निवारणार्थं प्रसंगमुखेन असद्धेतोः हेत्वाभासस्य निरूपणं भवति। अतः एतेन
ज्ञायते। यद्यपि तत्त्वचिन्तामणिकारैः साक्षात् संगतेः उल्लेखः न कृतः, तथापि दिदितिकारैः रघुनाथ शिरोमणिभिः प्रसंग संगते उल्लेखः कृतः। तैः उक्तमपि एतावता प्रबन्धेन सपरिकरं हेतुं निरूप्य तत्प्रसंगात् तदाभास स्वरूपं प्रतिजानीते। एतेन ज्ञायते सद्धेतु निरूपणानन्तरम् असद्धेतु निरूपणे अर्थात अवयव ग्रंथ निरूपणानन्तरं हेत्वाभास निरूपणे प्रसंग संगति भवति। एवंच तत्कार्यकारित्वात् एक कार्यकारित्वपि संगतित्वं तत्र संभवति इति मणिवाक्यात् ज्ञायते। अतः प्रसंग संगत्या एक कार्यकारित्व संगत्या वा हेत्वाभासस्य निरूपणम् अत्र विद्यते। तस्य हेत्वाभास पदस्य का व्युत्पत्ति इति जिज्ञासायाम् उच्यते। हेत्वाभास पदस्य व्युत्पत्तिद्वयं शास्त्रेषु परिलक्ष्यते। अर्थात हेतोः आभासः हेत्वाभासः। अनया व्युत्पत्त्या हेत्वाभास शब्दस्य अर्थः भवति हेतुदोषः। हेतुवद् आभासन्ते इति हेत्वाभासः। अनया व्युत्पत्त्या च हेत्वाभासस्य शब्दस्य अर्थो भवति दुष्ट हेतवः। एतेन ज्ञायते हेत्वाभास शब्दस्य व्युत्पत्तिद्वयं परिलक्ष्यते। सा च व्युत्पत्ति भिन्नार्थ सूचिका भवति। यदि हेत्वाभास पदस्य व्युत्पत्तिद्वयं परिलक्ष्यते तर्हि व्युत्पत्तिमुखेनापि हेत्वाभासस्य भेदः स्वीकर्तव्यः। तथापि तथैव च अत्र सूत्रकारेरपि आदौ हेतुवद् आभासन्ते इति हेत्वाभासः दुष्टहेतवः इति व्युत्पत्त्यर्थं स्वीकृत्य हेत्वाभासस्य विभागः प्रदर्शितः। तथैव विश्वनाथ पंचानन भट्टाचार्यैः अपि हेत्वाभास प्रकरणे अनेकांत विरुद्धश्च इत्यादि कारिकामुखेन हेत्वाभासस्य यो हि भेदः प्रदर्शितः स च भेदः हेतुवद् आभासन्ते इति दुष्टहेतुपरत्वं व्युत्पत्तिम् अभिलक्ष्य अत्रैव भेदः प्रदर्शितः। एतेन ज्ञायते यदि दुष्टहेतुपरत्वे हेत्वाभास पदस्य व्युत्पत्ति स्वीक्रियते तर्हि तादृशीं व्युत्पत्तिं स्वीकृत्य हेत्वाभासः पंचधा भिद्यते। तथा हि अनैकान्तिक नाम सव्यभिचारः असिद्धः विरुद्धः सत्प्रतिपक्षितः बाधितश्च एते पंच हेत्वाभासः दुष्टपरत्वेन अत्र गृह्यन्ते। एवंच दोषपरत्वेनापि नाम हेतो आभास हेत्वाभास इति व्युत्पत्तिमुखेनापि हेत्वाभासस्य भेदः पंचदः कर्तुं शक्यते। व्यभिचारः विरोधः असिद्धि सत्प्रतिपक्षः बाधश्च। एतेन दुष्टहेतुपरत्वेपि हेत्वाभासस्य पंचदः भेदः दोषपरत्वेपि पंचदा भेदः अत्र परिलक्ष्यते। परन्तु तत्र सामान्यलक्षणं वक्तव्यं। तर्हि हेत्वाभासस्य किं सामान्यलक्षणम् इति जिज्ञासायां तत्त्वचिन्तामणिकारैः गङ्गेशोपाध्यायैः मणिग्रन्थे आदौ हेत्वाभासस्य लक्षणत्रयम् उपस्थापितं। तत्र अनुमितिकारणीभूताभाव प्रतियोगी यथार्थ ज्ञान विषयत्वं हेत्वाभासत्वम् इति प्रथमलक्षणं। यद्विषयकत्वेन लिंगज्ञानस्य अनुमिति विरोधित्वं तत्त्वम् इति हेत्वाभासत्वम् इति द्वितीयं लक्षणं। ज्ञायमानं सद् अनुमिति प्रतिबंधकत्वं तत्त्वमिति हेत्वाभास पदस्य तृतीयं लक्षणम्। अर्थात मणिकारैः हेत्वाभासस्य लक्षणत्रयं मणिग्रन्थे उपस्थापितं। तत्र हेत्वाभासस्य लक्षणत्रयेषु यद् द्वितीयं लक्षणं भवति
यद विषयकत्वेन लिंग ज्ञानस्य अनुमिति विरोधित्वं तत्त्वं हेत्वाभासत्वं तमेव लक्षणम् अंगीकृत्य अत्र यद विषयकत्वेन ज्ञानस्य अनुमिति विरोधित्वं तत्त्वं हेत्वाभासत्वमिति हेत्वाभासस्य लक्षणमत्र उपपादितं भट्टाचार्यैः। तत्र इदमपि ज्ञातव्यं मणिग्रन्थे हेत्वाभासस्य द्वितीय लक्षणे यद लिंगम पदम विद्यते तच्च अविवक्षितम्, अतः द्वितीयकारे उक्तं लिंगम अविवक्षितम्। तत्र विवक्षा एव नास्ति। लिंगस्य अविवक्षितत्वात् लिंगपदस्य तत्र प्रयोजनमेव नास्ति इति आचार्याणां द्वितीयकाराणाम् आशयः। अतएव भट्टाचार्य अपि लिंगपदं परित्यज्य यद्विषयकत्वेन ज्ञानस्यानुमिति विरोधित्वं तत्त्वं हेत्वाभासत्वमिति हेत्वाभासस्य सामान्यलक्षणं प्रतिपादितम्। तत्र यद्विषयकत्वेन इत्यत्र यत्पदेन दोषः ग्राह्यः। अर्थात् पर्वतो वन्यमान् धूमात् इत्यत्र धूम हेतौ पक्षवृत्तिता पर्वतवृत्तिता भी विद्यते, वन्ये व्याप्तिरपि धूमे विद्यते इति कृत्वा धूमस्य सद्धेतुत्वं। परन्तु ह्रदो वन्यमान् धूमादित्यत्र धूम हेतौ यद्यपि वन्ये व्याप्ति विद्यते परन्तु ह्रदवृत्तिता धूमे नास्ति इति कृत्वा अयं हेतुः असद्धेतुः। अत्र हेत्वाभास लक्षणस्य लक्ष्यभूतः हेतु भवति असद्धेतुः। अत्र एव असद्धेतौ लक्षणस्य समन्वय विधेयः। तत्र ह्रदो वन्यमान् धूमादित्यत्र बाधादोष भवति वन्यभावान् ह्रदः इत्याकारक बाध एव भवति, यतो हि साध्याभावान् पक्षः बाधः इति बाधस्य लक्षणं विद्यते। अत्र साध्यं भवति वन्नी, अतः साध्यो वन्नी भवति, अतः साध्याभाव वन्यभाव तादृश वन्यभावान् ह्रदः भवति, अतः ह्रदो वन्यभावान् इत्याकारकं यद् ज्ञानं भवति तद् बाधज्ञानमेव। यदि वन्यभावान् ह्रदः इत्याकारकं बाधज्ञानं विद्यते तर्हि तादृशं बाधज्ञानं ह्रदो वन्यमान् इति अनुमितिं प्रतिबध्नाति। अर्थात ह्रदो वन्यमान् इत्याकारक पक्षासाध्यवान् इत्याकारिका या अनुमिति भवति तस्या अनुमितेः प्रतिबंधकं भवति वन्यभावान् ह्रदः इत्याकारकं बाधज्ञानम्। यतो हि तद्वत्ता बुद्धौ तदभावत्ता बुद्धेः प्रतिबंधकत्व स्वीकारात्। एवंच यथा तद्वत्ता बुद्धिं प्रति तदभावत्ता बुद्धेः प्रतिबंधकत्वं विद्यते तथैव तदभाव व्यापकत्ता बुद्धेरपि प्रतिबंधकत्वं स्वीक्रियते। एवंच यत्पदेन अत्र वन्यभावान् ह्रदः इत्याकारक बाधदोष गृह्यते। तादृश बाध विषयकं ज्ञानं वन्यभावान् ह्रदः इत्याकारकं बाधज्ञानम्। तादृशं बाधज्ञानं ह्रदो वन्यमान् इत्याकारकम् अनुमितिं प्रतिबध्नाति। अतः तादृश प्रतिबंधक नाम यद्विषय ज्ञानस्य अनुमिति विरोधित्वात् तत्त्वं च वन्यभावत् ह्रदरूपबाधे सत्वात् भवति लक्षण समन्वय। अर्थात वन्यभावद् ह्रद विषयक ज्ञानस्य ह्रदो वन्यमान् इत्याकारक अनुमिते विरोधित्वात् तत्त्वस्य वन्यभावत् ह्रदरूपबाधे सत्वात् भवति बाधे लक्षण समन्वयः। अत्र लक्षण समन्वयार्थं मुक्तावलिकारैः प्रतिपादितं व्यभिचारादि विषयकत्वेन ज्ञानस्य अनुमिति विरोधित्वात् ते दोषः। तत्र इदम् अवधेयं बाधज्ञानस्य तदभावत्वात्मकत्वात् तद्वत्ता बुद्धौ नाम अनुमित्यात्मक बुद्धौ प्रतिबंधको भवति। अनुमितेः साक्षात् प्रतिबंधकः बाधबुद्धि भवति, परंतु व्यभिचारादि ज्ञानं साक्षात् अनुमितिं नैव प्रतिबध्नाति।
अत्र अनुमिति प्रतिबद्ध्या भवति। बाधादि ज्ञानम प्रतिबंधकम भवति। प्रतिबद्धता अनुमितिनिष्ठा भवति। प्रतिबंधकश्च बाधादि ज्ञाननिष्ठा भवति। अत्र ज्ञान ज्ञानयोः प्रतिबद्ध्य प्रतिबंधक भावः। अनुमिति अपि ज्ञानात्मकं भवति, तत्र प्रतिबद्धत्वं, बाध ज्ञानं च ज्ञानात्मकं, तत्र प्रतिबंधकत्वं विद्यते। परन्तु व्यभिचारादि ज्ञानं साक्षात् अनुमितिं नैव प्रतिबध्नाति। अतएव यद्विषयकत्वेन ज्ञानस्य अनुमिति विरोधित्वम् इत्यत्र अनुमिति पदस्य अर्थः वक्तव्यः। तत्र लक्षणे प्रविष्टं यदि अनुमिति पदं तस्य अनुमिति पदस्य को अर्थ इति जिज्ञासायाम् उच्यते। यदि अनुमिति पदं स्वार्थपरकम् अनुमिति मात्रं गृह्यते तर्हि व्यभिचारादौ लक्षण समन्वय भवितुं नार्हति। कुतः? व्यभिचारादि ज्ञानस्य अनुमित्य अप्रतिबंधकत्वात्। यतोहि यद् विषयकत्वेन पर्वतो धूमवान् बन्हे इत्यत्र बन्य हेतु व्यभिचारी हेतु भवति। कुतः चेत् धूमाभावति अयगलकादौ बन्हे विद्यमानत्वात् साध्याभाववृत्ति व्यभिचार पदार्थो भवति। तत्र बन्य हेतु व्यभिचारी भवति। तर्हि धूमाभावद वृत्तिर्बन्नी इत्याकारक यत्पदग्राह्य व्यभिचार दोषः तद्विषयकं ज्ञानं धूमाभावद वृत्तिर्बन्नी इत्याकारकं व्यभिचार ज्ञानं नैव पर्वतो धूमवान् इति अनुमितिं प्रतिबध्नाति। अतः तत्र विरोधित्वस्य अभावात् तत्त्वस्य च अभावात् तत्र लक्षण अगमनात् भवति अव्याप्ति। यतोहि हेत्वाभासस्य लक्ष्यः व्यभिचारी अपि भवति, हेतु अपि भवति। तर्हि व्यभिचारी हेतौ लक्षणस्य असमन्वयात् भवति अव्याप्ति। तदव्याप्ते परिहारार्थं तत्र अनुमिति पदस्यापि अर्थः अत्र परिष्करणीयः। तथा च अत्र इदमपि अवधेयं यदि अनुमिति पदेन अनुमिति सामान्य परत्वं स्वीक्रियते तर्हि अनुमिति सामान्य पदेन घटाद्यनुमिति अपि ग्रहीतुं शक्यते। तादृश घटाद्यनुमितिं प्रति वन्यभाववान् हृदः इत्याकारक बाधज्ञानस्य अप्रतिबंधकत्वात् कुत्रापि लक्षण असमन्वयात् भवति असंभवः। अतः असंभव दोष वारणाय यदि यत्किंचित् अनुमिति परत्वं गृह्यते तर्हि हृदो वन्यमान् धूमाद् इत्यत्र वन्यभाववान् पर्वत इत्याकारक बाधज्ञानम् आदाय पर्वतो वन्यमान् इत्याकारक अनुमितेः प्रतिबंधकत्वात् नाम वन्यभाववान् पर्वत इति ज्ञानस्य बाधात्मक ज्ञानस्य पर्वतो वन्यमान् इत्यादि अनुमितेः प्रतिबंधकत्वात् तत्र सद्धेतौ धूमे लक्षण समन्वयात् भवति अतिव्याप्ति। अतः अनुमिति सामान्य परत्वे असंभवः, यत्किंचित् अनुमिति परत्वे अतिव्याप्ति। अतः उभय पक्षं परित्यज्य गदाधर भट्टाचार्य सामान्य निरुक्ति ग्रंथे प्रकृत पक्षक प्रकृत साध्य प्रकृतक हेतुकानुमिति परत्वं तैः अंगीकृतम्। तथा च हृदो वन्यमान् धूमाद् एतस्थले हृद पक्षक वन्य साध्यक धूम हेतुकानुमिति अत्र गृह्यते नान्यथा। परंतु तत्पक्ष तत्साध्यक तदहेतुकानुमिति ग्रहणेपि व्यभिचार ज्ञानस्य अनुमित्य अप्रतिबंधकत्वात् तत्र या अव्याप्ति भवति तदव्याप्ते परिहारार्थम अनुमिति पदम अजहत् स्वार्थ लक्षणया अनुमिति तत्करणान्यत्र परत्वमत्र ग्राह्यम्। तथा च किं भवति यथा काकेभ्य दधिरक्षताम् वस्तुतः शक्य संबंधो लक्षणा भवति। उक्तं च कारिकावलिकारेण लक्षणा शक्य संबंधस्तात्पर्यानुपपत्तितः। न्यायमते शक्य संबंधो लक्षणा भवति। गंगायां घोष इत्यत्र गंगातीरे लक्षणा क्रियते। तथा च गंगायां जलप्रभाये घोषस्य अनन्वयेपि गंगातीरे लक्ष्यार्थे गंगा तटे रूपे अर्थे घोषस्य अन्वयो भवति इति गंगातीर वृत्ति घोषा इत्याकारक शाब्दबोध जननात्
गंगापदस्य लाक्षणिकत्वं गंगातीरपदार्थस्य च लक्ष्यार्थः अस्माभिः नैयायिकैः स्वीक्रियते। सा च लक्षणा द्विविधा भवति, जहत्स्वार्था अजहत्स्वार्था। गंगायां घोष इत्यत्र गंगापदं स्वशक्यार्थं परित्यज्य अपरार्थं गृह्यते, नाम गंगातीरूपार्थं गृह्यते इति कृत्वा इयं च लक्षणा जहत्स्वार्थलक्षणा भवति। अजहत्स्वार्थलक्षणा भवति स्वार्थमपि बोधयति स्वेत्रार्थमपि बोधयति। यथा काकेभ्य दधिरक्षताम्, तत्र काकपदेन काकस्यापि बोधः भवति, काकेतर दधि उपघातकानाम् अपि तत्र बोधः भवति। अतः तद्वत् अत्रापि अनुमितिपदेन अजहत्स्वार्थलक्षणया अनुमितेरपि बोधः भवेत्, अनुमितिकरणस्यापि बोधः भवेत्। अतः अत्रापि अजहत्स्वार्थलक्षणया अनुमितिपदम् अनुमिति तत्करणान्यपरत्वं गृह्यते। एतेन किं जायते? बाधज्ञानस्य साक्षात् अनुमितेः प्रतिबंधकत्वात् तत्र लक्षणसमन्वयो भवितुमर्हति। एवञ्च व्यभिचारादिज्ञानस्य साक्षात् अनुमिति अप्रतिबंधकत्वेपि अनुमितिकरणस्य व्याप्तिज्ञानादे प्रतिबंधकत्वात् तत्रापि लक्षणसमन्वयो भवितुम् अर्हति। कुत इति चेत् यद्विषयकत्वेन ज्ञानस्य नाम व्यभिचारज्ञानस्य साध्याभाववद् वृत्तिज्ञानस्य, अर्थात् पर्वतो धूमवान् वह्नि इत्यत्र धूमाभावद् वृत्तिर्वह्नि इत्याकारक व्यभिचारज्ञानस्य पर्वतो धूमवान् इत्याकारक अनुमिते अप्रतिबंधकत्वेपि धूमाभावद् अवृत्तिर्वह्नि इत्याकारक व्याप्तिज्ञानस्य प्रतिबंधकत्वात् तत्त्वस्य च व्यभिचारे सत्वात् भवति लक्षणसमन्वयः। अतः व्यभिचारादौ लक्षणसमन्वयार्थम् अनुमितिपदम् अनुमिति तत्करणान्यपरत्वम् अवश्यम् अभ्युपेयम्, तथा च सर्वत्र लक्षणसमन्वयो भवितुम् अर्हति। अत्र यद्विषयकत्वेन ज्ञानस्य अनुमिति विरोधित्वमिति यद् लक्षणं प्रतिपादितं तत् हेतौ कथं गच्छति इति यदि जिज्ञासा भवति, अर्थात यदि दोषपरत्वमेव इदं लक्षणं स्वीक्रियते तर्हि दोषे लक्षणसमन्वयो भवति इति कृत्वा दुष्टे न गच्छति इति दुष्टे अव्याप्ति, यदि दुष्टलक्षणस्य स्वीक्रियते तर्हि दोषे गच्छति इति कृत्वा दोषे अतिव्याप्ति, दुष्टे न गच्छति इति कृत्वा दुष्टे अव्याप्ति। अतएव दीर्घकारे उच्यते यथाश्रुतम् इदं लक्षणं दोषाणाम् एव, अर्थात यद्विषयकत्वेन ज्ञानस्य अनुमिति विरोधित्वं तत्त्वमिति हेत्वाभासस्य यद् लक्षणम् उपपादितं तत् हेतु दोषाणाम् एव। दोषवत्वं च दुष्टत्वं। दोषवत्वं केन संबंधेन? तर्हि स्वविषयक ज्ञान विषय प्रकृत हेतुतावच्छेदकवत्व संबंधेन अत्र दोषवत्वं दुष्टत्वं ग्राह्यम्। अर्थात हृदो वह्निमान् धूमादित्यत्र वन्यभाववान् हृदः इत्याकारकं यद्विषयकं बाधज्ञानं गृह्यते तस्य हृदो वह्निमान् इत्याकारक अनुमिते विरोधित्वात् तत्त्वस्य च वन्यभाव हृदरूपबाधे सत्वात् भवति लक्षणसमन्वय। तथापि धूमे हेतौ न गच्छति इति कृत्वा भवति अव्याप्ति, तद्वारणाय उच्यते धूमेपि लक्षणगमनं भवति, तच्च गमनं स्वविषयक प्रकृत हेतुतावच्छेदक नाम स्वज्ञान विषय प्रकृत हेतुतावच्छेदक वत्व संबंधेन, अर्थात स्वपदेन अत्र तादृश बाधः दोषः तद्विषयक ज्ञानं भवति वन्यभावान् हृदः धूमश्च इत्याकारक समूहालंबनं ज्ञानम्। तादृश समूहालंबने ज्ञाने विषया भवन्ति हृदोपि भवति वह्निरपि भवति अभावोपि भवति धूमोपि भवति। तेषु ज्ञान विषयेषु प्रकृत हेतु धूमो भवति, हेतुतावच्छेदकं धूमत्वं भवति, तादृश धूमत्ववत्वस्य धूमे सत्वात् भवति दुष्टेपि लक्षण समन्वयः। अस्याः अनुमितेः प्रतिबंधकः यथा वन्यभाववान् पर्वत इत्याकारक भ्रमात्मकं बाधज्ञानं भवति तद्विषयत्वस्य वन्यभावेपि सत्वात् तत्र वन्यभावेपि लक्षणसमन्वयात् भवति अतिव्याप्ति। तस्यापि वन्यभाव विषयकस्यापि
स्वरूप संबंध विशेष रूपत्वात् तत्र अतिव्याप्ते परिहारार्थम अत्र यद विषयकत्वेन इत्यत्र तृतीयार्थ जो अवच्छेदकः सच अवच्छेदक न तो स्वरूप संबंध विशेष अपितु अनतिरिक्त वृत्तित्व रूपावच्छेदक अत्र स्वीकार्यः तथा च यद्रूपावच्छिन्न विषयक निश्चयत्व व्यापिका यतो हि अनतिरिक्त वृत्तित्व अर्थ भवति स्वव्यापक तत्कत्वम् तथा च लक्षण स्वरूपम यद्रूपावच्छिन्न विषयक निश्चयत्व व्यापिका प्रकृतानुमिति प्रतिबंधकता तद्रूपवत्वम् एतादृशं लक्षणम् अभ्युपेयम् तथा च शुद्ध वन्यभाव विषये अनुमित्य अप्रतिबंधकत्वात् तस्य अतिरिक्त विषयत्वात् तत्र नाति व्याप्ति मुक्तावलीकारे ही आदौ हेत्वाभासस्य विभागः प्रतिपादितः कारिकामुखेन मुक्तावल्यां च आदौ हेत्वाभासस्य लक्षणं प्रतिपादितं तत्र लक्षणान्तर्गत तृतीया पदेन कीदृश अर्थग्राह्यः तस्य अर्थस्य अत्र प्रतिपादनं कृतम् एवञ्च यद् विषयकत्वेन इत्यस्य किमर्थं यादृश विशिष्ट विषयकत्वार्थ ग्रहणीय तस्यापि परिष्कार अत्र उपपादितः अनेन क्रमेण अनुमिति पदम यद उपात्तम लक्षणांतर्गतम यद अनुमिति पदम अस्ति तस्याः अनुमितेः कीदृश अर्थः अत्र ग्रहणीय अनुमिति मात्रार्थकत्वं गृह्यते अथवा अनुमिति करणमात्रपरत्वं गृह्यते अथवा अनुमिति तत्करणान्यतर परत्वं गृह्यते अस्य विचारः अस्मिन् प्रकरणे अस्माभिः तत्तस्थलाभिप्रायेण अत्र उपस्थापितः एवञ्च कस्मिन् स्थले पंचहित्वाभासानां परिगणनं भवितुम् अर्हति तस्यापि उल्लेखः कृतः अनेन क्रमेण हेत्वाभास लक्षणस्य यथामति अत्र विचारः उपस्थापितः एभिः शब्दैरेव अत्र समेषाम् आचार्याणां कृते छात्राणां कृते च स्वकीयं हार्दं कृतज्ञतां निवेद्य अत्रैव उपरमामि धन्यवादाः नमो नमः।